अवसृष्टा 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 परापतशरव्ये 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 ब्रह्मसगुंसिता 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 अवसृष्टा परापतशरव्ये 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 ब्रह्मसगुंसिता गच्छामित्राम् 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 प्रविशमैषाम् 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 कञ्चनोच्छिषः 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 गच्छामित्राम् गच्छामित्राम् प्रविशमैषाम् प्रविशमैषाम् कञ्चनोच्छिषः कञ्चनोच्छिषः गच्छामित्राम् प्रविशमैषाम् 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 कञ्चनोच्छिषः
गच्छामि त्वां प्रविशमैषां कञ्चनोच्छिषः गच्छामि त्वां प्रविशमैषां कञ्चनोच्छिषः गच्छामि त्वां प्रविशमैषां कञ्चनोच्छिषः गच्छामि त्वां प्रविशमैषां कञ्चनोच्छिषः गच्छामि त्वां प्रविशमैषां कञ्चनोच्छिषः गच्छामि त्वां प्रविशमैषां कञ्चनोच्छिषः गच्छामि त्वां प्रविशमैषां कञ्चनोच्छिषः गच्छामि त्वां प्रविशमैषां कञ्चनोच्छिषः गच्छामि त्वां प्रविशमैषां कञ्चनोच्छिषः गच्छामि त्वां प्रविशमैषां कञ्चनोच्छिषः गच्छामि त्वां प्रविशमैषां कञ्चनोच्छिषः गच्छामि त्वां प्रविशमैषां कञ्चनोच्छिषः गच्छामि त्वां प्रविशमैषां कञ्चनोच्छिषः गच्छामि त्वां प्रविशमैषां कञ्चनोच्छिषः अवसृष्टा परापतश्चरव्ये ब्रह्मसगुंसिता गच्छामि त्वां प्रविशमैषां कञ्चनोच्छिषः अवसृष्टा परापतशरव्ये ब्रह्मसगुंसिता गच्छामि त्वां प्रविशमैषां कञ्चनोच्छिषः गच्छामि अवसृष्टा परापतशरव्ये ब्रह्मसगुंसिता गच्छामि त्वां प्रविशमैषां कञ्चनोच्छिषः मर्माणि ते वर्मभिः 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 छादयामि सोमस् छादयामि सोमस् छादयामि सोमस् छादयामि सोमस् छादयामि सोमस् छादयामि सोमस् मर्माणि ते वर्मभिश्चादयामि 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 सोमस् त्वाराजामृतेनाभिवस्ताम् त्वाराजामृतेनाभिवस्ताम् त्वाराजामृते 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 नाभिवस्ताम् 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 त्वाराजामृते नाभिवस्ताम् त्वाराजामृते नाभिवस्ताम् त्वाराजामृते नाभिवस्ताम् त्वाराजामृते नाभिवस्ताम् मर्माणि ते वर्मभिश्चादयामि सोमस्त्वाराजामृतेनाभिवस्ताम् मर्माणि ते वर्मभिश्चादयामि सोमस्त्वाराजामृते नाभिवस्ताम् मर्माणि ते वर्मभिश्चादयामि सोमस्त्वाराजामृतेनाभिवस्ताम् मर्माणि ते वर्मभिश्चादयामि सोमस्त्वाराजामृते नाभिवस्ताम् मर्माणि ते वर्मभिश्चादयामि सोमस्त्वाराजामृतेनाभिवस्ताम् मर्माणि ते वर्मभिश्चादयामि सोमस्त्वाराजामृते नाभिवस्ताम् मर्माणि ते वर्मभिश्चादयामि सोमस्त्वाराजामृतेनाभिवस्ताम् मर्माणि ते वर्मभिश्चादयामि सोमस्त्वाराजामृते नाभिवस्ताम् मर्माणि ते वर्मभिश्चादयामि सोमस्त्वाराजामृतेनाभिवस्ताम्
मर्माणि ते वर्मभिश्चादयामि सोमस्त्वा राजामृतेनाभिवस्ताम् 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 उरोर्वरीयो वरिवस्ते उरोर्वरीयो वरिवस्ते उरोर्वरीयो वरिवस्ते उरोर्वरीयो वरिवस्ते उरोर्वरीयो वरिवस्ते उरोर्वरीयो वरिवस्ते अस्तु जयन्त्वन्ता अस्तु जयन्तन्त्वा अस्तु जयन्त्वन्त्वा अस्तु जयन्तन्त्वा अस्तु जयन्तन्त्वा अस्तु जयन्तन्त्वा अस्तु जयन्तन्त्वा अस्तु जयन्तन्त्वा मनुमदन्तु देवाः मनुमदन्तु देवाः मनुमदन्तु देवाः मनुमदन्तु देवाः मनुमदन्तु देवाः मनुमदन्तु देवाः अस्तु जयन्तन्त्वा मनुमदन्तु देवाः अस्तु जयन्तन्त्वा मनुमदन्तु देवाः अस्तु जयन्तन्त्वा मनुमदन्तु देवाः अस्तु जयन्तन्त्वा मनुमदन्तु देवाः अस्तु जयन्त्वन्ता अस्तु जयन्तन्त्वा मनुमदन्तु देवाः अस्तु जयन्तन्त्वा मनुमदन्तु देवाः उरोर्वरीयो वरिवस्ते उरोर्वरीयो वरिवस्ते अस्तु जयन्तन्त्वा मनुमदन्तु देवाः अस्तु जयन्तन्त्वा मनुमदन्तु देवाः उरोर्वरीयो वरिवस्ते अस्तु जयन्तन्त्वा मनुमदन्तु देवाः उरोर्वरीयो वरिवस्ते अस्तु जयन्तन्त्वा मनुमदन्तु देवाः उरोर्वरीयो वरिवस्ते अस्तु जयन्त्वन्त्वा मनुमदन्तु देवाः उरोर्वरीयो वरिवस्ते अस्तु जयन्तन्त्वा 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 मनुमदन्तु देवाः
उरोर्वरीयो वरिवस्ते अस्तु जयन्तन् त्वामनुमदन्तु देवाः उरोर्वरीयो वरिवस्ते अस्तु जयन्तुं त्वामनुमदन्तु देवाः उरोर्वरीयो वरिवस्ते अस्तु जयन्तन् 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 त्वामनुमदन्तु देवाः मर्माणि ते वर्मभिश्छादयामि सोमस्त्वा राजामृतेनाभिवस्ताम् उरोर्वरीयो वरिवस्ते अस्तु जयन्तन् त्वामनुमदन्तु देवाः मर्माणि ते वर्मभिश्छादयामि सोमस्त्वा राजामृते नाभिवस्ताम् उरोर्वरीयो वरिवस्ते अस्तु जयन्तन् त्वामनुमदन्तु देवाः मर्माणि ते वर्मभिश्छादयामि सोमस्त्वा राजामृतेनाभिवस्ताम् उरोर्वरीयो वरिवस्ते अस्तु जयन्तन् त्वामनुमदन्तु देवाः अवसृष्टा परापतः शरव्ये ब्रह्मसगुंसिता गच्छामित्रां प्रविशमैषां कञ्चनोच्छिषः मर्माणि ते वर्मभिश्छादयामि सोमस्त्वा राजामृतेनाभिवस्ताम् उरोर्वरीयो वरिवस्ते अस्तु जयन्तन् त्वामनुमदन्तु देवाः अवसृष्टा परापतः शरव्ये ब्रह्मसगुंसिता गच्छामित्रां प्रविशमैषां कञ्चनोच्छिषः मर्माणि ते वर्मभिश्छादयामि सोमस्त्वा राजामृते नाभिवस्ताम् उरोर्वरीयो वरिवस्ते अस्तु जयन्तन् त्वामनुमदन्तु देवाः अवसृष्टा परापतः शरव्ये ब्रह्मसगुंसिता गच्छामित्रां प्रविशमैषां कञ्चनोच्छिषः मर्माणि ते वर्मभिश्छादयामि सोमस्त्वा राजामृतेनाभिवस्ताम् उरोर्वरीयो वरिवस्ते अस्तु जयन्त्वं त्वामनुमदन्तु देवाः यत्र बाणाः सम्पतन्ति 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 कुमारविशिखा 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 इव इव कुमारविशिखा इव कुमारविशिखा इव कुमारविशिखा इव कुमारविशिखा इव यत्र बाणाः सम्पतन्ति कुमारविशिखा इव यत्र बाणाः
सम्पतन्ति कुमारा विशिखा इव यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव इन्द्रो नस्तत्र वित्रः इन्द्रो नस्तत्र वृत्रः इन्द्रो नस्तत्र वित्रः इन्द्रो नस्तत्र वृत्रः इन्द्रो नस्तत्र वित्रः इन्द्रो नस्तत्र वृत्रः विश्वाः शर्म यच्छतु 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 इन्द्रो नस्तत्र वित्रः विश्वाः शर्म यच्छतु इन्द्रो नस्तत्र वृत्रः विश्वाः शर्म यच्छतु इन्द्रो नस्तत्र वित्रः विश्वाः शर्म यच्छतु इन्द्रो नस्तत्र वृत्रः विश्वाः शर्म यच्छतु इन्द्रो नस्तत्र वित्रः विश्वाः शर्म यच्छतु इन्द्रो नस्तत्र वृत्रः विश्वाः शर्म यच्छतु आशिष्यिशानो वृषभो न युग्मो घना घनः क्षोभणश्चर्षणीना सङ्क्रन्दनो निमिष एकवीरः शतगुंसेना अजयत् साकमिन्द्रः सङ्क्रन्दनेना निमिषेण जिष्णुना युत्कारेण दुश्चवनेन दृष्टुना तदिन्द्रेण जयत तत्सह द्वैयुधो नर इषुहस्तेन वृष्णा सैषु हस्तै शनिसंज्ञभिर्वशे सज्ञस्रष्टा सयुध इन्द्रो गणेन सगुंसृष्टजित् सोमपाबाहुषर्ध्यो ऊर्ध्वदन्वा प्रतिहिता दिरस्ता बृहस्पते परिदीया रथेन रक्षोहामित्रागम् अपबाधमानः प्रभञ्जन् सेना प्रमृणो युदाचयन्नस्माकमेत्यवितारथाना गोत्रविदं गोविदं वज्रबाहुञ्जयन्तमज्ञ
प्रमृणन्तमोजसा इमगुं सजाता अनुवीरयध्वमिन्द्रगुं सखायो नुसगुं रभध्वम् विज्ञायस्तविरः प्रवीरः सहस्वान् वाजी सहमान उग्रः अभिवीरो अभिसत्त्वा सहोजा जैत्रमिन्द्ररथमातिष्ठ गोवित अभिगोत्राणि सहसागाहमानो दायो वीरः शतमन्युरिन्द्रः दुश्चवणः पृतनाषाढयुध्योऽस्माकगुं सेना अवतु प्रयुत्सु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा यज्ञः पुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो यन्त्वग्रे इन्द्रस्य विष्णो वरुणस्य राज्ञा आदित्यानां मरुतागुं शर्द उग्रम् महामनसां भुवनच्यवानान् घोषो देवानान् जयतामुदस्तात् अस्माकमिन्द्रः समितेषु ध्वजेष्वस्माकं इषवस्ता जयन्तो अस्माको वीरा उत्तरे भवन्त्वस्मानुदेवा अवताहवेषु उद्धर्षय मघवन्नायुधायुत्सत्त्वनामकानां महाकंसे उद्वृत्रहन्वाजिनान् जयतामेतु घोषः उपप्रेत जयता नरस्थिरावः सन्तु बाहवः इन्द्रो वः शर्म यच्छत्वनादृश्या यथा सत अवसृष्टा परापतः शरव्ये ब्रह्म सगुंसिता गच्छामित्रां प्रविशमैषां कञ्चनोच्छिषः मर्माणि ते वर्मभिश्चादयामि सोमस्त्वा राजामृतेनाभिवस्ता उरोर्वरीयो वरिवस्ते अस्तु जयन्तन्त्वामनुमदन्तु देवाः यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव इन्द्रो नस्तत्र वृत्रः विश्वाः शर्म यच्छतु आशुशिशानो वृषभो न युध्मो घनाघनः शोभनश्चर्षणीना सङ्क्रन्दनो निमिष एकवीरश्चतगुंसेन अजयत् साकमिन्द्रः सङ्क्रन्दनेनानिमिषेण जिष्णुना युत्कारेण जिश्चवणेन धृष्णुना तदिन्द्रेण जयत तत्सह द्वंयुधो नर इषु हस्तेन वृष्णा स इषु हस्तैः सनिषङ्घिभिर्वशी सग्स्रष्टा सयुध इन्द्रो गणेन सगुंसृष्टचित् सोमपाबाहु शर्द्योद्वदन्वा प्रवेद विरस्ता बृहस्पते परिदीयारतेन रक्षोहामित्रागुम् अपबाधमानः प्रभञ्जन् सेन प्रमृणो युधा जयन्नस्माकमेध्य विदारधाना गोत्रविदङ्गो विदं वज्रबाहुञ्जयन्तमज्म प्रमृणन्तमोजसा इमगुं सजाता अनुवीरयध्वमिन्द्रगुं सखायोर्नुसगुं प्रभध्वम् बलविज्ञायस्तविरः प्रवीरः सहस्वान् वाजी सहमान उग्रः अभिवीरो अभिसत्त्वा सहोजाजैत्रमिन्द्ररथमादिष्ट गोवित अभिगोत्राणि सहसागाहमानो दायो वीरः शतमन्युरिन्द्रः
दुश्चवणः प्रतनाषाढयुध्योऽस्माकगुंसेना अवतु प्रयुत्सु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा यज्ञः पुर एतु सोमः देवसेनानामभिभञ्जतीनाम् जयन्तीनाम् मरुतो यन्त्वग्रे इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानाम् मरुतागुं शर्त उग्रम् महामनसाम् भुवनच्यवानान् घोषो देवानाम् जयतामुधस्तात् अस्माकमिन्द्रः संवृतेषु ध्वजेष्वस्माकय्या इषवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्त्वस्मानु देवा अवताहवेषु उद्धर्षयमघवन्नायुधान्युत्सत्त्वनाम् मामकानाम् महागुंसि उत्पृत्तहन्वाजिनां वाजिनां युद्रथानां जयतामेतु घोषः उपप्रेत जयता नरस्थिरावः सन्तु बाहवः इन्द्रो वः शर्म यच्छत्वना दृष्ट्या यथा सथ अवसृष्टा परापतः शरव्ये ब्रह्म सगुंशिता गच्छामित्रां प्रविशमैषां कञ्चनोच्छिषः मर्माणि ते वर्मभिश्चादयामि सोमस्त्वाराजामृते नाभिवस्ताम् उरोर्वरीयो वरिवस्ते अस्तु जयन्तं त्वामनुमदन्तु देवाः यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव इन्द्रो नस्तत्र वित्रः विश्वाः शर्म यच्छतु आशुशिशानो वृषभो न युग्मो घना घनः क्षोभणश्चर्षणीनाम् सङ्क्रन्दनो निमिष एकवीरः शतगुंसेना अजयत्साकमिन्द्रः सङ्क्रन्दनेना निमिषेण जिष्णुना युत्कारेण दुश्चवनेन धृष्णुना तदिन्द्रेण जयत तत्सह द्वैयुधो नरयिषु हस्तेन वृष्णा सैषु हस्तैः सनिषङ्गिभिर्वशे सग्रस्रष्टा सयुध इन्द्रो गणेन सगुंसुष्यजित्सोमपाबाहुषर्द्यो ददन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीयारथेन रक्षोहामित्रागुम् अपबाधमानः प्रभञ्जन् सेना प्रवृणो युधा जयन्नस्माकमेद्य विदारदाना गोत्रविदं वज्रबाहुञ्जयन्तमज्म प्रमृणन्दमोजसा इमगुं स जाता अनुवीरयध्वमिन्द्रगुं सखायो नुसगुं रभध्वम् बलविज्ञाय सविरः प्रवीरः सहस्वान् वाजी सहमान उग्रः अभिवीरो अभिदत्त्वा सहोजा चैत्रमिन्द्ररथमादिष्टगोवित अभिगोत्राणि सहसागाहमानोद्धायो वीरः शतमन्नुरिन्द्रः दुश्चवणः प्रतनाषाढयुध्योऽस्माकगुंसेना अवतु प्रयुत्सु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा यज्ञः पुर एतु सोमः देवसेनानामभिभञ्जतीनाम् जयन्तीनाम् मरुतो यन्त्वग्रे इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानाम् मरुतो गुंशर्ध उग्रम् महामनसाम् भुवनच्यवानाम् घोषो देवानाम् जय
जयतामुधस्तात् अस्माकमिन्दः समृतेषु द्वयेष्वस्माकञ्या इषवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्त्वस्मानुदेव अवताहवेषु उद्धर्षय मघवन्नायुधान् युत्सत्त्वनां मामकानां महापुंसे उद्वृत्त हन्वाजिनां वाजिनां युध्यथानां जयतामेतु घोषः उपप्रेत जयता नरस्थिरावः सन्तु बाहवः इन्द्रो वः शर्म यच्छत्वनादृश्या यथा सथ अवसृष्टा परापतः शरव्ये ब्रह्म सगुंसिता गच्छामित्रां प्रविशमैषां कञ्चनोच्छिषः मर्माणि ते वर्मभिश्चादयामि सोमस्त्वा राजामृतेनाभिवस्ता उरोर्वरीयो वरिवस्ते अस्तु जयन्त्वं त्वामनुमदन्तु देवाः यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव इन्द्रो नस्तत्र वृत्रः विश्वाः शर्म यच्छतु ॐ शान्तिः शान्तिः शान्तिः।